भाजनं यत्रदाते पुरुषस्तव जन्नित्यं प्रदामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलाय ब्रह्मणि रामस्तेषां जयस्तेषां कुलस्तेषां पराभवः एतावन्यमनिष्यामो हृदयस्तु जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। श्री लक्ष्मी नारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, श्री वृंदराभ्यां नमः, अरुन्धती वसिष्ठाभ्यां नमः, श्री सीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो वेदविभ्यो नमो नमः। पूर्वोक्तमंगलभेदसिद्धायां शुभदिनौ परमेश्वरप्रीत्यर्थं श्री महाकाली महालक्ष्मी समेत विद्याधरस्पति देवता प्रीत्यर्थं लोककल्याणार्थं श्री पंचमी वसंत पंचमी संदर्भे विशेष पंचामृताभिषेक सहित षोडशोपचार पूजां करिष्ये। तदङ्गकलशाराधनं करिष्ये। कलशे गन्धपुष्पाक्षतैरभ्यर्च्य कलशस्योपरि हस्तं निधाय ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रस्समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथयजुर्वेदः सामवेदोऽख्यधर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः ॐ आकलशेषु धावति पवित्रे परिशिच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदगुं सर्वं विश्वा भूतान्यापः प्राणावा आपः पशवापो नमपो मृतम् पो विराडापस्वराणापश्चन्दाकुस्यापो ज्योतिकुष्यापो यजोकुष्यापः सत्यमापः सर्वा देवतापो भूर्भुवस्सुवरापो। गंगे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेर्यो जलेऽस्मिन् सन्निधिं कुरु। कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी कविख्याताः पञ्चगङ्गाः प्रकीर्तिताः। आयान्तु देवी पूजार्थं कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य पुष्पाक्षतान् गृहीत्वा ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिः सेदसादनम्। वक्रतुण्ड महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री महागणाधिपतये नमः। ध्यायामि श्री महागणाधिपतिम् आवाहयामि श्री महागणाधिपतये नमः। नवरत्नखचित हेमसिंहासनं समर्पयामि श्री महागणाधिपतये नमः। पादयोः पाद्यं समर्पयामि श्री महागणाधिपतये नमः। हस्तयोः अर्घ्यं समर्पयामि श्री महागणाधिपतये नमः। मुखे आचमनीयं समर्पयामि औपचारिक स्नानम्। ॐ आपोहिष्ठापयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यपतमोरसस्तस्य भाजेते हनः उषतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्वथा आपो जनयथा जनः। औपचारिक स्नानं समर्पयामि अथ फलोदक स्नानं। याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगुं हसः फलोदकेन स्नपयामि अथ शुद्धोदक स्नानम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव विशिष्टायां शुभतिथौ समेत श्री विद्या
विद्या सरस्वती देवतामुद्दिश्य श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वती देवता प्रीत्यर्थं श्री विद्या सरस्वती देवालय आश्रित वर्गानां बालक वर्गानां ब्राह्मणानां सर्ववर्णानां राजा राष्ट्र ग्राम यजमान आचार्य अर्चक पाठक प्रचारक आचार्यादिभिः सह सकल संपत् समुद्यर्थं श्री ग्रामे स्थितानां क्षामानामर महामारी प्रवेश अग्नि भय जाल चोरादि समस्त पीड़ा निवारण द्वारा लोक कल्याण सिद्ध्यर्थं समस्त भक्तजनानां निरंतरं धर्माचरण सिद्धि द्वारा धर्म कार्येषु परंपराभिवृद्ध्यर्थं భక్తులందరూ కూడా మమానుకోండి ఒకసారి మీ గోత్రాలు పేర్లు చెప్పుకోండి సర్వేషాం భక్తజనానాం గోత్రోద్భవస్య నామధేయస్య సహ కుటుంబస్య సపుత్రకస్య సపుత్రికస్య సంభ్రాతృకస్య సమనివారవర్గస్య సబాంధవస్య ఆయుష్యాభివృద్ధ్యర్థం అస్మాకం సహ కుటుంబానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री पंचमी महापर्वणि पुण्य काले श्री महाकाले महालक्ष्मी समेत विद्या सरस्वती देवता प्रीत्यर्थं विशेष नाना द्रव्योदक पूर्वक अभिषेक अलंकार अर्चन पूजाख्यं कर्म करिष्ये ओम गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रुण्वन्नोतिभिस्येदसादनम् ओम नमो गणेशाय नमः गुरु ब्रह्मा गुरुर्विष्णुर् गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः श्री गुरुभ्यो नमः हरिः ओम ओम या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रान्विता या वीणा वरदन्नमण्डितकरा या श्वेतपद्मासना या ब्रह्मा त्रिशङ्कर प्रभृतिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती विश्वेशजाढ्यापः विश्वम्भरीं विशालाक्षीं वर्गल्गिरिनिवासिनीं विद्या सरस्वतीं वन्दे वीणा पुस्तकधारिणीं श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः ओम कल्लोलोल्लसितामिताब्धलहरी मध्ये विराजन्मणि द्वीपे कल्पकपाटिका परिवृते कादम्बवाट्युज्ज्वले रत्नस्तम्भसहस्र निर्मित सभा मध्ये विमानोत्तमे चिन्तारत्न विनिर्मिते जननिते सिंहासनं भावये दुर्गे कात्यायनी देवी शाम्भवी शंकर प्रिये मया भक्त्या कृतां पूजां गृहाण त्वं सुरेश्वरी श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः ध्यायामि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः एनाङ्कानलभानुमण्डलसत्श्रीचक्रमध्यस्थितां बालार्कद्युतिभासुरां करतले पाशाङ्कुजो बिभ्रतीं चापं बाणमपि प्रसन्नवदनां कौसुम्भवर्णां शुकां तां त्वां चन्द्रकलापतं समकुटां चारुस्मितां भावये श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः आवाहयामि तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषाणाम् ईशानादिमहेश रुद्रसचिजब्रह्माण्डपादोन्नतां लक्ष्म्यालङ्कृतदिव्यरत्नविलसत् सिंहासने सुस्थिरे ईषद्भक्तिदया त्वदीयचरणां भोजार्चिनो वित्तवान् इच्छाज्ञानक्रियात्मिकासनमिदं दास्यामि तेषां भवे श्री महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः नवरत्न खचित हेमसिंहासनं समर्पयामि अश्वपूर्वां प्रथमध्यां लक्ष्मी ज्ञान सुधार्णवदनेनापूर्यपात्रार्घ्यकम् लक्तालङ्कृतपादपङ्कजयुगम् सङ्क्षाल्य भक्त्या पुनः लक्ष्मीरञ्जित हेमधामकलशे नापूर्य शीताम्बुना आचम्यार्थमिदम् प्रकल्पितमहम् गृह्णातु तेषां भवे पादयोः पाद्यं समर्पयामि ॐ कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिहोपक्वये श्री ह्रीङ्कारोक्त्यसुवर्णकल्पितकलालङ्कारसिंहासने ह्रीङ्कारान्त सरस्वती च यमुना गङ्गाजलैरावृतम् ह्रीङ्कारादिसमस्तशुद्धकलशैः संस्तूयमानं मुदा ह्रीङ्काराङ्कित हेमवर्णमहिमा ह्रीङ्कारनादप्रिये श्री महाकाली महालक्ष्मी
महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः हस्तयोः अर्घ्यं समर्पयामि ओम चन्द्रां प्रभासाय यशसा ज्वलन्तीं श्रीलोके देवयष्टामुदारां तां पद्मिनीं सुरभिनो मुखाकरत्प्रणायुगुंशिदारिषदो प्रणो देवी सरस्वती नाम विद्यवतो गौरी विमाय सलिलाय लक्ष्मीर्वदे विवदे साचतुष्पदे अष्टापदी नवपदी बभूति सहस्राक्षर परमे व्योमन्न सत्त्वमिव विद पुनः पुनन्तो यत्र धीरा मनसा वाचमग्रता अत्रासगाय सख्यानि जानते भद्रैधा लक्ष्मीर्धीराधिवाची श्री विद्या सरस्वती नमः मधुराश्रमयामि मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीर्नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्याम् देवी सरस्वती वाजेभिर्वाजिनीवती धीरामविद्यवतो गौरी विमाय सलिलानि रक्षत्येकपदे त्रिपदे सा चतुष्पदे अष्टापदी नवपदी बभूवति सहस्राक्षर परमे व्योमन्न ॐ सत्त्वविभजनमापुनन्तो यत्र धीरा मनसा वाचमग्रता अत्रासगाय सख्यानि जानते भद्रैहा लक्ष्मीर्विहिताधिवासी महाकाली महालक्ष्मी समेत श्री विद्या सरस्वत्यै नमः शर्करया स्नापयामि शर्करस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ॐ या फलिनीर्या फला पुष्पायाश्च पुष्पे बृहस्पति प्रसूतास्तानो मुञ्चन्वरुमसः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतो सौरेवाय सलिलानि रक्षत्येकपदे त्रिपदे सा चतुष्पदे अष्टापदी नवपदी बभूवति सहस्राक्षर परमे व्योमन्न पुनन्तो यत्र धीरा मनसा वाचमग्रता अत्रासगाय सख्यानि जानते भद्रैधा लक्ष्मीर्निहिताधिवासी श्री विद्या सरस्वत्यै नमः फलोदकेन स्नापयामि अथ शुद्धोदकस्नानम् भवस्तान ऊर्जेतधारण महेनायिक्षेयो शिवनमोरसस्तस्य भाले देहनः अरण्यमामवो यस्य क्षया यन्मखा आपो जनयथा जनः नासुजयः पावकायासु जारः कशभोजास्विन्द्रः अग्नीयार्भन्देवास्तानावश्यकृस्यो न भवन्तु मध्ये सत्यानृते अवपश्यञ्जनानां दशुजयो याः पावकास्तानावश्यकस्यो न भवन्तु अन्धेवोदिति कृण्वन्ति भक्षीया अन्तरिक्षे बहुधा भवन्ति पृथिवीं वयसोन्द्रन्ति युक्तास्तानावश्यकस्यो न विविधेभ्यश्च वो नमो नमः आजीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठभ्यो यावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याघ्रेभ्यो विद्यन्तेभ्यश्च वो नमो नमः वराभ्यस्त्रिगुणहरेभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्राजपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः शल्यकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः नक्षभ्यः पृथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जुष्टेभ्यो जानेभ्यश्च वो नमो नमः ईशभ्यः धन्वगभ्यश्च वो नमो नमः प्रभेभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो
वस्वन्याय जनमस्रोदस्याय जद्वीप्याय ज्येष्ठाय जगनिष्ठाय जनमः पूर्वजाय चापराय च नमो मध्यमाय चापकल्पाय च नमो जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावधान्याय च नमो वन्याय च कक्ष्याय च नमः शवाय च प्रतिश्रवाय च आशुषेणाय च सुरभाय च नमः शूराय च वविन्धतो च नमो वर्मिणे च वरोधिने च नमो बिल्बिने च भजने च नमः श्रुताय च श्रुतसेनाय च ओलङ्गभ्याय च हनन्याय च नमो धृष्णवे च प्रमशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुखिमते च नमः स्कीष्णेतवे च युधिने च नमः सायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च रस्याय च नमो नाट्याय च वैनन्दाय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च ईद्रियाय च दप्याय च नमो भात्याय च रेष्मिने मे मयश्च मे प्रियञ्च मे कामश्च मे सोमः नमस्करोमि जगदम्ब विश्वमालिनी माता की